हरि ओम् गणेशपञ्चरत्नम् मुदाकरातमोदकं सदा विभुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं न ओदितातभास्वरं नमः सुरारिनित्यरं नतादिकावधुत्तरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेदरोदरं वरं भवे भवत्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चनातिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वशर्वनं प्रपञ्चनाशभीषणं धनञ्जयाविभूषणं कपोलदानवारणं भजे पुराणवारणम् निदान्तकान्तिदन्तकान्तिमन्तकान्तिकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेशपञ्चरत्नमादरेन्मयोन्महं प्रजल्पतिप्रभातके हृदस्वरं गजेश्वरम् अरोगतामदोषतां सुसायितीं सुपुत्रतां समायुतायैरष्टभूतिमभ्युपैति सोचिरा समायुतायैरष्टभूतिमभ्युपैति सोचिरा।